वन्दे संस्कृतमातरं सर्वेभ्यः सुप्रभातं स्वस्ति श्री शुभकृत् नाम संवत्सरस्य चैत्रबहुलचतुर्दश्याः शुक्रवासरस्य तदनु द्वाविंशत्युत्तरद्विसहस्रतमवर्षस्य एप्रल् नवविंशतितमदिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम् इयं संस्कृतभारती तेलङ्गाणा सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका अनन्या कनिकल्पुला वार्तासम्पादकः सामलमोहनः अद्यतनवार्ताः

अमरनाथ यात्रार्थम् अस्य मासस्य एतावता पञ्जीकरणे आरब्धे सति एतावता नवनवत्यधिकपञ्चशतोत्तरविंशतिसहस्रभक्ताः पञ्जीकरणं कृतवन्तः एषा यात्रा आगामि जून् मासस्य त्रिंशत्तमदिनाङ्कात् आगस्ट् मासस्य एकादशदिनाङ्कं यावत् त्रिचत्वारिंशत् दिनानि प्रचलिष्यति इति गुजरात् राज्यस्य कच् मरुभूमौ षडशीतिवर्षीया वृद्धा महिला ह्यः अचेतना भूत्वा पतिता आसीत् तत्र वाहनव्यवस्था नास्ति इत्यनेन कारणेन सप्तविंशतिवर्षीया वर्षा पार्मर् नामनी आरक्षकप्रमुखा एतां वृद्धा महिलां ह्यः स्वभुजयोः उन्नीय या पञ्चकिलोमीटर्स् यावत् दूरम ऊढ़्वा सुरक्षित प्रदेशम् प्रापितवती अस्याहा कार्यम् दृष्टवा सहरदयाहा एताम भूरी प्रशम इति कर्नाटक राज्यस्य बेंगलुरु नगरे स्थिते अक्षरभवने परह्यः उत्तरदक्षिणकर्नाटकप्रान्तयोः द्वादशदिवसीयः शिबिरचालकप्रशिक्षणवर्गः प्रारब्धः आसीत् परह्यः कर्नाटकदक्षिणप्रान्तस्य उपाध्यक्षस्य श्रीमतः हनुमन्तरायप्पामहोदयस्य अध्यक्षत्वेन सञ्चालिते अस्मिन् उद्घाटन कार्यक्रमे मुख्यातिथिरूपेण साफ्ट्वेर् तन्त्रज्ञः श्रीमान् सुरेशमहोदयः समागत्य छात्रान् उद्बोधितवान् आसीत् वर्गेस्मिन् प्रान्तद्वयात् षट्पञ्चाशत् शिक्षार्थिनः अन्ये प्रशिक्षकाः च भागं गृहीतवन्तः आसन् भारतस्य उपराष्ट्रपतिः श्रीमान् वेङ्कय्यानायडुमहोदयः ह्यः आन्ध्रप्रदेशस्य स्वर्णभारत् ट्रस्ट् संस्थाभवने निःशुल्कवैद्यशिबिरमेकम् आरभ्य भाषणं कुर्वन् प्रत्येकस्मिन् ग्रामे ग्रन्थालयः देवालयः वैद्यालयः सेवालयः च अवश्यं भवेयुः चलचित्राणि बसमेतम् गत्वा द्रष्टुं योग्यानि यथा अश्लीलरहितानि हिंसा हिंसारहितानि च भवेयुः इत्येवं सूचितवान् आसीत् तेलंगाणाया भाग्यनगरे संस्कृतपरषद श्री भाष्यम विजयसारथिवर्य सवतविदिवसी राष्ट्रीय संगोष्ठी आरवती निदेशक श्रीमता नीलकंठवर्ध्यक्ष सचाते अस्ंभोत्सव कार्यक्रम मुख्यातिथिपेण शातवाहन विश्वविद्यालयस्य से कुलपति आचार्य एस् मल्लेश् महोदयः भागं गृहीत्वा भाषणं कृतवान् तथैव अस्मिन् कार्यक्रमे संस्कृतभारत्याः प्रान्ताध्यक्षः श्रीमान् महोदयः अन्ये बहवः महापण्डिताः भागं गृहीतवन्तः आसन् इति वार्ताः अद्यतनं सुभाषितम् अदण्ड्यान् दण्डयन् राजा दण्ड्यांश्चैवाप्य दण्डयन् अयशो महदाप्नोति नरकं चाधिगच्छति भावः शिक्षार्हान् अदण्डयन् शिक्षानर्हान् च दण्डयन् राजा अपकीर्तिं नरकं च प्राप्नोति अर्थात् दुष्टशिक्षणं शिष्टरक्षणं च राजधर्मौ भवतः इति अस्तु श्वः प्रभाते नूतनवार्ताभिस्सह पुनर्मेलिष्यामः तावत्पर्यन्तम् मङ्गलं भवतु धन्यवादाः जने जने रामायणचरितं प्रियजनभाषा संस्कृतम्